ஹரி ஓம். ஸ்ரீமன் நாராயணீயம் 91வது தசகம். பக்தி ஸ்வரூப தத்காரிய வர்ணனம். பக்தி மகத்வம். ஸ்ரீகிருஷ்ணத்வத்பாதோபாசனமபயதமம் பத்தமித்யார்த்ததிருஷ்டேः மர்த்யஸ்யார்த்தஸ்ய மன்யே व्यपसरति भयं येन सर्वात्मनैव। यत्तावत्त्वत्प्रणीतान् इह भजनविधीन् आस्थितो मोहमार्गे धावन् अप्यावृताक्षः स्खलति न कुहचेद् देवदेवाखिलात्मन्। भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि। जात्यापीह स्वपाकस्त्वयि निहितमनः कर्मवागिन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदात् विप्रवर्यः। भीतिर्नाम द्वितीयाद् भवति ननु मनः कल्पितञ्च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्ति बुद्ध्या निरुन्ध्याम्। मायाविद्धे तु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तत्त्वां भक्त्या महत्या सततम् अनुभजन् ईशभीतिं विजह्याम्। भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां सङ्गमेन। तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखाद् उन्मिषद्भिः त्वन्माहात्म्यप्रखारैर्भवति च सुदृढा भक्तिरुद्धूतपापा। श्रेयो मार्गेषु भक्तावधिकबहुमतेर्जन्म कर्माणि भूयः गायन् क्षेमाणि नामान्यपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा। उद्यद्धासः कदाचेत् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम्। भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमथेस्त्वन्मयान्यानमानि। त्वत्सेवायां हि सिद्ध्येन् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपथे यत्नभेदं विनैव। नो मुह्यन् क्षुद्दृढाध्यैर्भवशरणिभवैः त्वन्निलीनाशयत्वात् चिन्ता साधत्यशाली निमिषलवमपि त्वत्पदात् अप्रकम्पः। इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिकत्वा। बबोधात्। ज्योत्स्नाभिस्त्वन्नखेन्दोः अतिकशिशिरितेनात्मना सञ्चरेयम्। भूतेष्वेषु त्वदैक्यस्मृतिसमधिगतौ नाधिकारो अधुना चेत् त्वत्प्रेम त्वत्कमैत्री झटमतिषु कृपा द्विट्षु भूयादुपेक्षा। अर्चायां वा समर्चा कुतुकमुरुतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम्। आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलि विवशगतीन् दुःखजाले क्षिपन्ति। त्वन्माया मा अभिभून् माम् अयि भुवनपथे कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवधत् अयि विभो सिद्धयोगी प्रबुद्धः। दुःखान्यालोक्य जन्तोष्वलमुदित विवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद् उद्भवत् भक्तिभूमा। मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशया शेषरोगान्। पवनपुरपते नाशया शेषरोगान्। पवनपुरपते नाशया शेषरोगान्। श्री गुरुवायूरप्पा शरणम्।